श्रीकृष्णपरब्रह्मणे नमः। रुक्मिण्युवाच श्रुत्वा गुणान् भुवनसुन्दर शृण्वतान्ते निर्विश्य कर्णविवरैर्हरतोऽङ्गतापम् रूपं दृशां दृशिमतामखिलार्धलाभं त्वय्यच्युता विशति चित्तमपत्रपं मे। कात्वा मुकुन्द महती कुलरूपशीलविद्यावयो द्रविणधामभिरात्मतुल्यं धीरापतिं कुलवती न वृणीत कन्या काले नृसिंहनरलोकमनोभिरामम्। तन्मे भवान् खलु वृतः पतिरङ्गजायामात्मार्पितश्च भवतोऽत्र विभो विधेहि। मा वीरभागमभिमर्शतु चैद्याराद्गोमायुवन् मृगपतेर्बलिमम्बुजाक्ष। पूर्तेष्टदत्तनियमव्रतदेव विप्र गुर्वर्चनादिभिरलं भगवान् परेशः। आराधितो यदि गदाग्रज एत्यपाणिं गृह्णातु मे नदमघोषसुतादयोन्ये। श्वोभाविनि त्वमजितोद्वहने विदर्भान् गुप्तः समेत्य पृतनापतिभिः परीतः। निर्मध्य चैध्यमगधेशबलं प्रसह्य मां राक्षसेन विधिनोद्वहवीर्यशुल्काम्। अन्तःपुरान्तरचरामनिहत्य बन्धून् त्वामुद्वहे कथमिति प्रवदाम्युपायम्। पूर्वेद्युरस्ति महती कुलदेवयात्रा यस्यां बहिर्नववधूर्गिरिजामुपेयात्। यस्याङ्घ्रिपङ्कजरजस्नपनं महान्तः वाञ्छन्त्युमापतिरिवात्मतमोपहत्यै। यद्यम्बुजाक्षनलभेय भवत्प्रसादं जह्यामसून्व्रतकृशान् शतजन्मभिः स्यात्। हरिः ओम्।